देवे प्रपन्नाति हरि प्रसीद प्रसीद मातर जगतो खिलसे प्रसीद विश्वेश्वरि पाहि विश्वं त्वं ईश्वरी देवि चराचरस्थं। बह संजय राणा छुस पन्नस सारसी बट समाजस, पन्नस सारसी हिंदू समाजस अत जोड़ित प्रणाम करान। देवी ओसुस विनती करान, ही माता, युस ये महाभयंकर महामारी हुंद रूप धारण कोरुत कोरोना वायरस किस रूपस मज, मज अस पे गस खुश, अस पे रोज प्रसन्न प्रसीद विश्वेश्वरी पाहि विश्वम। ही जगत अम्बा वन बख्श अस पे रोज संतुष्ट, यथ विश्वस कर कल्याण, अस दि अम महामारी नश जल्द अज जल्द छुटकार। यस कत छन यानी सृष्टि हुन निर्माण गोमुत मानवता बार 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 यथन संकटन हुन सामन कोर्मुत। मार्कंडेय पुराण युस सठा बड़ो पुराणो मज तो पुरातन पुराणो मज मान यवान अत 117 अध्याय, 117 अध्यायो मज अत लगभग 8,500 श्लोक युस बृहत मार्कंडेय पुराण देवी भागवत तह अमुक हिस्स। अत बड़ अत्यंत महत्वपूर्ण रहस्यमय ग्रंथ अमुक हिस्स यथ चंडी वनान या दुर्गा सप्तशती वनान या देवी महात्म्य वनान। यम 13 अध्याय, 81 अध्याय पे 93 अध्यायन तान यम 700 श्लोक। यह देवी समर्पित यह खंड। अम 8मे अध्याय मन वनान 48 श्लोकस मज वैष्णवी चक्रबेनसे रुधिरस्रवासु संभवे सहस्रशो जगत् व्याप्तं त्रत्पमाने महासुरे। रक्त बीज ओस अख राक्षस, मानतो यह कोरोना वायरस। बहुत वनान सानन ग्रंथन मज बड़ उल्लेख आमुत कर, यह साइंटिफिक। ये मानवता तंग गई राक्षसो या यमवे वायरसो विकराल रूप धारण कर जगत अम्बाई पे यमन वायरसन हुंद खतर नाश करने खतर पान अवतरण करन। दपान रक्त बीज अत सप्तशती मन अत 8मे अध्याय हंदिस 48मे श्लोकस मज यस बह वन ओसुस परान, रक्त बीज गो अख राक्षस अख खड़ा युस मानवता तो देवताहन खत्म लो कर। अमिस ओस यह शक्ति कि युथुई अमिस भगवती प्रहार अस करान, अम सद शरीर मज युथुई खून कतर ओस पेवान, अत ओस 700 अख रक्त बीज गसान खड़ा। बराबर तिथे पे यथ पे कोरोना वायरस कतान प्यूत खंड आसे जमा गोमुत या खड़ा गोमुत, यह बनियाव अख वनकस पेंडेमिक गो सारसी विश्वस मज फहलियाव यह अमिस रक्त बीज सुन अमिस कोरोना वायरस सुन जाल आव ژबा पर फहलाव। यथे पे युस यह रक्त बीज अमि श्लोकस मज वनान, युथुई हबी वैष्णवी ही जगतम्बा ऐ रक्त बीजस पे प्रहार कोरुत तो रक्त बीजस यूत खून। یِمن ہبی گٔے موج تیٖتۍ رختہٕ ویٖز کھڑا کہِ سورُے یُس یہِ وِشوٕ چھُ، سورُے یُس یہِ دھرتی چھِ، یہِ ہبی آیہِ رختہٕ بیٖز راکھشس سۭتۍ بٔرِتھ۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ کورونا وایرس کہِ اَمہِ وایرس سۭتۍ سٲرٕے پرٛتھوی وٕنکٮ۪ن گرٛست چھِ گٔمٕژ، چھِنہ بٔرِتھ آمٕژ ژوا پٲرۍ۔ ہی موج وۄنۍ کیٛاہ کَرو؟ ماجہِ بھوانہِ کوٚر اکھ نوٚو روٗپ دارن ییٚمِس بدرکٲلی وَنان چھِ، تہٕ أمِس بھگؤتی کوٚر پانے یُتھ یہِ کہِ أمۍ کٔر زٮ۪و تیٖژ بٔڑ کھڑا یُتھ اَتھ سٲرسٕے دھرتی کَور گوٚو، تہٕ کوٚرُن پرٛہار أمِس رختہٕ بیٖزس، أمِس کورونا وایرسس، یُس أمِس خوٗنہٕ قطر قطر اوس نیران، یہِ لیوٚوُن زیوِ سۭتۍ۔ بالٲخٕر مۄکلیو أمِس سورُے خوٗن تہٕ یہِ روٗد پَتہٕ صرف ڈانٛچے یوت، أمِس کوٚرُن گرٛاس۔ أتھۍ کَتھ روٗپَس منٛز؟ کٲلی ہِنٛدِس روٗپَس منٛز۔ یِمن مےٚ ووٚن پرٛمان کِس روٗپَس منٛز، یہِ چھُ دُرگا سپتشتی ہِنٛدِس ٲٹھمہِ ادھیاے ہِنٛدِس 48 شولوکَس منٛز لیٖکھِتھ۔ یہِ یُس لگ بگ ٲٹھمہِ ادھیاے ہُنٛد 40 پٮ۪ٹھٕ 38 شلوک چھُ، سُہ چھُ یِم اَمی کَتھِ ہُنٛد ورنن۔ گوٚو شاسترن منٛز تہٕ پرٛانٮ۪ن شاسترن منٛز چھُ ورنن ییٚمہِ وِزِ راکشس یا یِم وایرس وِکلار روٗپ دارن کران چھُ، اَمہِ وِزِ چھُ یِہوٚے مہامٲری سکشم آسان یِمن ناش کرنہٕ خٲطرٕ۔ کُس کَتھ روٗپَس منٛز؟ جینتی منگلا کالی بدرکالی کپالنی دُرگا کھما شِوا داتری سوہا سودا نموستُتے۔ یہِ چھُ یہِ منتر، یہِ چھُ کٲلی سمرپِت منتر، کیٛازِ یِتھٮ۪ن شکتین ہُنٛد سمہار تہٕ شمن ہیٚکہِ کٲلی کٔرِتھ۔ اَمی کِنۍ چھِ وَنان ییٚمہِ وِزِ سۄ، کیٛازِ زگتھمبایہِ چھُ مہاماری تہِ ناو، بھوٲنی سٲستر نام یِم پران آسن تِمن چھُ پتہ مہاماری ونندرا ژٕ، یہِ چھِ أسۍ بھگوتی ہُنٛد ناو پران۔ بھگوتی ہُنٛد 528 ناو چھُ مہاماری۔ ییٚمہِ وِزِ یہِ أمۍ سُنٛد شانت آسہِ کرناوُن، اَمہِ وِزِ گژھِ کٲلی ہٕنٛدِس روٗپس پوٗزا کَرٕنۍ، یہِ چھُ سپتشتی منٛز ؤنِتھ۔ گوٚو ییٚمہِ وِزِ یِتھۍ پرکوٗپ آسن کھڑا گژھان، اَمہِ وِزِ یُس سٮ۪دٕ سمپُٹ منتر چھُ یہِ شانت کرنہٕ خٲطرٕ، سُہ چھُ یِہوے جینتی منگلا کالی بدرکالی کپالنی دُرگا کھما شِوا داتری سوہا سودا نموستُتے۔ وۄنۍ گوٚو یِم أسۍ کٲشِرۍ بَٹہٕ چھِ، أسۍ چھِ شاخت، شاخت گوٚو أسۍ چھِ بھگؤتی ہٕنٛدۍ وۄپاسک۔ مےٚ چھُ پرٛانہِ واریاہہِ لَٹہِ برونٛٹھ تہِ ووٚنمُت کہِ کشمیٖر چھُ شاختہٕ دیش تہٕ یِم أسۍ بَٹہٕ چھِ، أسۍ چھِ منہٕ کِنٮ۪تھ۔ بَٹہٕ چھِ وَنانٕے سنسکرت پٲٹھۍ تٔمِس یُس نیٚبرۍ کِنۍ شایوی باسہِ مگر أنٛدرۍ کِنۍ آسہِ شاختو۔ اَسہِ چھِ کینٛہہ منتر یَتھ سٮ۪دٕ منتر، یِمن پرٛنو وَنان چھِ، یِمن بیٖزٕ منتر چھِ، تَتھ منٛز چھُ اَسہِ سٮ۪دٕ منتر اکھ یَتھ ایم کلیٖم تہٕ سو وَنان چھِ، ییٚمیُک پنچستوی منٛز تہِ ذِکِر چھُ۔ چھُنہ ایندرسیو شراسنس ددتے مدے للاٹم پربام، یٔتھۍ شلوکس منٛز چھُ یِم ایم کلیٖم تہٕ سو، یِمن ترٛشوٕنی بیٖزٕ منترن ہُنٛد مہما اَتھ ورنِتھ۔ اَتھ یُس یہِ مہامٲری شمن کرنہٕ خٲطرٕ، رختہٕ بیٖزس ناش کرنہٕ خٲطرٕ یُس یہِ کٲلی ہُنٛد منتر چھُ، کٲلی پرسن کرنہٕ خٲطرٕ اَتھ چھُ یہِ پرٛنو جوڑُن۔ اَمہِ سۭتۍ چھُ یہِ مٲنۍتو تُہۍ چھُو، تۄہہِ چھُ انترِکشس منٛز اکھ ویان سوزُن، تُہۍ چھُو اَتھ لاگان راکٮ۪ٹ۔ راکٮ۪ٹ گوٚو یِہوے یُس یہِ بیٖزٕ منتر چھُ۔ اس لیے چھِ میٲنۍ وٮ۪نتی پنٛنِس سٲرسٕے سماجس، أسۍ کرو ویشوِک سطرس پٮ۪ٹھ ساتھ چھُ وٕچھمُت کشمیٖر جوتِش سنگرہ، تَتھ منٛز چھُ لیٖکھِتھ منتر سادھنا ہِنٛدِ خٲطرٕ کِتھۍ مُہورت گژھن آسٕنۍ۔ اگر سۄ آتھوار آسہِ، اُتر آشاڑا نکشتر آسہِ، سروار تہٕ سِدِ یوگ آسہِ، سِریہِ نہٕ آسہِ وُنہِ لوٗسمُت آسہِ نہٕ سِری کِہیٖنۍ، اَمہِ وِزِ ہسا گژھن یِم سٮ۪دٕ سمپُٹ منتر پرٕنۍ یُس یِمن سارنٕے چیٖزن ہُنٛد دھیان کٔرِتھ آو، یۄس یِنہٕ واجیٚنۍ آتھوار دوٚیمہِ مییُک دۄہ چھُ۔ اَسہِ کوٚر نِرنے کہِ شام چہِ 6:45 پٮ۪ٹھٕ 7:15 تام یُس یہِ اوٚڑ گنٹہٕ چھُ، اَتھ منٛز کرو أسۍ یہِ منتر سٮ۪د، اَمیُک دشام کرو۔ وۄنۍ گوٚو ساموٗہِک کانٛہہ چیٖز کرنہٕ سۭتۍ چھُ سپنٛد کرٛیٹ گژھان، گوٚو اَمہِ سۭتۍ چھِ وایبریشنز کرٛیٹ گژھان۔ ییٚمہِ وِزِ أسۍ یہِ سٮ۪ٹھاہن جاین کرو، أکسٕے سمجس پٮ۪ٹھ کرو، اَمیُک یہِ چھُ منتر پھلی بوٗت گژھان، یہِ چھُ بنان بلِشٹ منتر، یہِ چھُ اَتھ چھُ سٮ۪د پھل میلان۔ اس لیے کرٕ بہٕ اَکہِ لَٹہِ بیٚیہِ ویٚنتی، بیٚیہِ کرو أسۍ یہِ اَتھ منٛز وِدِ پوٗروک تہِ زن گوٚو مہاگنیش سٕنٛز تہِ کرو پوٗزاے ہن، گُروٗ مہاراج سٕنٛز تہِ کرو پوٗزاے ہن۔ پتہٕ چھُ کینٛہہ چیٖز سپتشتی منٛزٕے یِم شِو پاروتی سموادس منٛز چھِ۔ بھگوان شنکر چھُ پاروتی پرژھان، ہی ما ژٕ وَن بہٕ، ہی زگتھمبا، ہی میٲنۍ اردانگنی، ژٕ وَن بہٕ کلیُگس منٛز کیٛاہ چھُ ساروی کھۄتہٕ شرٛیشٹھ اُپاے ییٚمہِ سۭتۍ انگرہ سپدِ کلیوٗ کٮ۪ن مانون۔ تتھ چھِ ونان، تٔمۍ ووٚننس یُس ہبا پاٹھ کرِ سَتہٕ شلوٗکی دُرگاہ ہُنٛد، اَمہِ یِمن سَتن شلوٗکن ہُنٛد تہِ کرو پاٹھ۔ بیٚیہِ چھُ سٲنِس اَسہِ چھُ بیٛاکھ اَتھ، کیٛازِکہِ سپتشتی ہُنٛد کُنہِ منترُک زپ کرنہٕ خٲطرٕ چھُ پیٚوان نِوارن منترُک تہِ زپ کرُن۔ أسۍ کرو تَمہِ نِوارن منترُک تہِ ترٛیٚیہِ لَٹہِ ایم کلیٖم سو، أسۍ کرو نِوارن منترُک تہِ ترٛیٚیہِ لَٹہِ زپ۔ سُہ چھُ نِوارن منتر گوٚو ایم ہرٛیٖم کلیٖم چامُنڈاے وِچے۔ اَمہِ پتہٕ چھُ سٲنِس رُدریامل تنترس منٛز یُس سٮ۪ٹھاہ بوٚڑ اکھ وُزُر چھُ، اَتھ منٛز چھُ ونان کہِ ییٚلہِ ہسا دُرگاہ ہُنٛد مہاکٲلی ہُنٛد زپ آسہِ کرُن، اَمہِ خٲطرٕ ہسا چھِ یہِ دپ زپ سٮ۪د گژھنہٕ خٲطرٕ ہسا چھُ کُنٛز، تتھ ہسا چھِ ونان سِدھ کُنجکا ستوتر۔ أسۍ کرو اَمیُک تہِ پاٹھ۔ تَمہِ پتہٕ کرو أسۍ دیوی ہُنٛد کوَژ۔ کوَژ گوٚو شیٖلڈ، کوَژ گوٚو بھگوتی چھُ آدِپتہِ آسان، ادھکار آسان سانٮ۪ن الگ الگ انگن ہٕنٛز رکشا کرُن۔ أسۍ وَنو بھگوتی آز اَتھ کوژس منٛز، مٲج یُس یہِ سون یہِ وِرٛہد سماج ہِندوٗ سماج چھُ، وِشیش کر کٲشُر بَٹہٕ سماج چھُ، اَمہِ کٮ۪ن شریٖرن ہٕنٛدٮ۪ن وِبھِن انگن کر بہٕ پنٛنِس اَتھ روٗپس منٛز، یتھ روٗپس زن گوٚو نیترن کمہِ روٗپہٕ کرکھ، زنگن کمہِ روٗپہٕ کرکھ، ہیدگس کمہِ روٗپہٕ کرکھ، یتھ کر بہٕ رکشا، تتھ چھِ ونان کوژ۔ تَمہِ پتہٕ کرو أسۍ موٗلہٕ منترُک دشام، جینتی منگلا کالی بدرکالی کپالنی دُرگا کھما شِوا داتری سوہا سدا نمستے ایم کلیم سو۔ تہٕ تَمہِ برٛونٛٹھ کرو گۄڈنٮ۪تھٕے دھیان ہن، تَمہِ پتہٕ کرو یہِ۔ تہٕ تَمہِ پتہٕ کرو أسۍ ییٚلہِ دیوتا بھگوتی مہشاسُر ود، یُتھُے بھگوتی مہشاسُر ود کوٚر تہٕ دیوتا کٔرِن مۄکھ، تہٕ تَمہِ پتہٕ کٔر دیوتاہو بھگوتی ہٕنٛز آرادھنا تہٕ ووٚنہوس موج یِتھ پٲٹھۍ ژےٚ وٕنکٮ۪نس أسۍ مُکھتہٕ کٔرِتھ مہشاسُر سٕنٛدِ بایہِ سۭتۍ، ژٕ روز سدا سرودا اَسہِ ساہتس پٮ۪ٹھ تہٕ ژٕ روز پنٛنہِ یِمو آیُدو سۭتۍ، شنکہٕ سۭتۍ، چکرٕ سۭتۍ، گدایہِ سۭتۍ اَسہِ ساہتس پٮ۪ٹھ رکشا کران۔ سُہ چھُ ژوٗرمہِ سپتشتی ہٕنٛدِ ژوٗرمہِ ادھیایہِ ہٕنٛدِ 24وِمہِ پٮ۪ٹھٕ 27وِمہِ شلوک ہُنٛد شوٗلے نہٕ پاہِنوٗ دیوی۔ پتہٕ کرو اَمیُک تہِ پاٹھ۔ پتہٕ چھِ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ منتر، 5 6 سٮ۪دٕ سمپُٹ منتر وِشو کلیانہٕ خٲطرٕ، تِمن ہُنٛد پاٹھ۔ پتہٕ کرو أسۍ بھوٲنی سہسر نامُک اَکہِ منترُک پاٹھ۔ پتہٕ کرو پنچستیوی ہٕنٛدِ اَکہِ منترُک پاٹھ۔ تہٕ پتہٕ ییٚمہِ وِزِ اَتھ چھُ آمُت وننہٕ، ییٚمہِ وِزِ سپتشتی ہُنٛد پاٹھ آسو کران، تَمہِ پتہٕ ہسا گژھِ ماجہِ بھگتی کھما پنگٕنۍ، تتھ چھِ اپراد کھماپن ستوتر پران۔ پتہٕ پرو سُہ۔ تَمہِ پتہٕ پرو أسۍ ییٚمِس بدرکٲلی ہٕنٛز اَسہِ یہِ پوٗزا کران چھِ، أمِس ہٮ۪مو پتہٕ وردان یُس ابھِنو گُپتن أمِس وردان ہیوٚتمُت چھُ سرٛشٹو سنستھاپنایہِ روٗپس منٛز۔ تہٕ پتہٕ کرو ساموٗہِک روٗپس منٛز پرو سٲری لاسٹس پٮ۪ٹھ۔ سپتشتی ہُنٛدُے منتر، دیہے سوبھاگیم آروگیم دیہی مے پرمم سُکھم روٗپم دیہے جیم دیہے یشو دیہے دِشو جہے۔ تہٕ برٛونٛٹھٕے دیُت اَمہِ خٲطرٕ یہِ سورُے پرچے مےٚ تاکہِ یہِ بوزو أسۍ یہِ سورُے پاٹھ برٛونٛٹھٕے، اَکہِ دۄیہِ لَٹہِ بوزو، فیس بُکس پٮ۪ٹھ تہِ ترٛاوو، ریڈیو شارداہس پٮ۪ٹھ تہِ اَنو، باقین جاین تہِ اَنو، تاکہِ اَسہِ گژھِ یہِ پرٛٮ۪کٹِس یہِ کرنہٕ برٛونٛٹھ کہِ أسۍ کِتھ پٲٹھۍ چھُ یہِ کَرُن، أسۍ تھاوو پوٗرٕ یہِ ہیٚچھِتھ تہٕ سمیَس پٮ۪ٹھ برابر دوٚیمہِ تٲریٖخ آتھوارِ دۄہ شامچہِ 6:45 پٮ۪ٹھٕ 7:15 تام کَرو یہِ پاٹھ۔ موج بھگوتی دِیِن اَسہِ سفلتا، اَمہِ کورونا وایرس نِش دِیِن مُکتی، رکھیا کٔرِن اَمہِ بلایہِ نِش، یِتھ پٲٹھۍ رخت بیٖزس ناش کوٚرُن یِتھے پٲٹھۍ کٔرِن اَتھ کووِڈ وایرسس تہِ ناش۔ سروے بھونتु سُکھِنا سروے سنتु نِرامیا سروے بھدرانہِ پشنتو ما کچِت دُکھ باگ بھویت۔ स्वस्थ श्री गणेशाय नमः। पूजा आरंभ करने से पहले घर के सभी लोग मुंह हाथ धोकर और अनुष्ठान करने तक विशेष इस बात का ध्यान रहे कि सात्विक आहार का ही सेवन किया जाए। ये कोई व्रत करना आवश्यक नहीं है, अपितु सात्विक रहना ही, निर्मिष रहना अनिवार्य होगा। कोविड प्रोटोकॉल का ध्यान रखते हुए अपना अपना स्थान ग्रहण करें और सर्वप्रथम धूप और दीप प्रज्वलन करें। विशेषकर ध्यान रहे जितनी देर हम ये अनुष्ठान करेंगे उतनी देर धूप और दीप दोनों जलते रहें और अंत में जो इसमें इस अनुष्ठान में जो हमको विभूति प्राप्त होगी धूप के भस्म के रूप में, उस विभूति का तिलक सभी घर के सदस्य श्रद्धापूर्वक करें और यदि वो विभूति बचे तो रोज उस विभूति का तिलक लगाकर ये मन में संकल्प रहे कि हम इस महामारी कोरोना वायरस से मुक्त रहे और शीघ्रातिशीघ्र ये जो महामारी है ये इस जगत से नष्ट हो जाए और तब तक हम सकुशल रहे, परिवार सकुशल रहे, समाज सकुशल रहे, देश सकुशल रहे। अब हम पूजा आरंभ करेंगे। ओम शुक्लां वरदरां विष्णां शिशुवर्णां चतुर्भुजां प्रसन्नवदनां ध्याये सर्वघ्नोपशान्तये। अपि विद्यार्थिसिद्ध्यर्थं पूजतु यासुररपि सर्वविघ्नसिद्धि तस्मै गणाधिपतये नमः। सुमुखे चेकदन्तश्च कपिलो गजकर्णकालम्बोदरस्य विकटो विघ्नराजो गणाधिपः। धूमकेतु गणाध्यक्षो बालचन्द्रो गजानना द्वादशेताय नमामि गणेशस्य महात्मनः। या पाठे शृणुयात् वापि स लभेत् सिद्धिमुत्तमं विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नतस्न जायते। गुरु ब्रह्मा गुरु विष्णु गुरु साक्षात् महेश्वर गुरुर्येव जगत् सर्वं तस्मै श्री गुरवे नमः। सप्तश्लोकी दुर्गा। देवी तं भक्ति सुलभे सर्वकार्य विदायिनी कल्लोहि कार्य सिद्ध्यर्थम उपायं ब्रूहे यत्नतः। देव्योवाच शृणु देव प्रवक्ष्यामि कलो सर्वेष्टेन साधनं मया तवेव स्नेहा अम्बा सुत्ति प्रकाशते। ॐ ज्ञानीनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रेष्यति। दुर्गे समरता हर्षभीतमशेषजन्तो स्वस्ते समरतां मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारण्यका तदन्या सर्वोपकारकरणाय सदार्धचेत्या। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। शरणागतीनार्थ परित्राणपरायणे सर्वशास्त्रहरे देवी नारायणी नमोस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ते समन्वते भयभयस्त्राहिनो देवे दुर्गदेवे नमोस्तुते। रोगान् अशेषान् अपहंस तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् तम् आश्रितानां न विपुर्नराणां तम् आश्रिता हयाश्रयतां प्रयान्ति। सर्वा बाधा प्रशमना त्रैलोक्यस्य अखिलेश्वरी एवमेव तया कार्या अस्माद्वैरिविनाशनं निवारणमन्त्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डाय विचये। ॐ ऐं ह्रीं क्लीं चामुण्डाय विचये। ॐ ऐं ह्रीं क्लीं चामुण्डाय विचये। अथ देवी कवचम। ॐ अस्य श्री चंडी कवचस्य ब्रह्मा ऋषि अनुष्टुप छंदा चामुंडा देवता अंगन्यासोक्तमात्रो बीजं दिग्बंधा देवतास्तत्त्वं श्री जगदम्बा पीतर्थे सप्तशती पाठांगत्वेन जपे विनियोगा। ॐ नमश्चंडिकाये। मार्कण्डेयो वाच ॐ यत् गुह्यं परमं लोके सर्वरक्षाकरणं यन्य कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्य गुह्यतमं विप्रो सर्वभूतोपकारकं दिव्यास्तकवचं पुण्यं तत्शृणुषु महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रि च महागौरी चाष्टमं नवम्यं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता। उक्ते तान्यनामानि ब्रह्मणैव महात्मना। अग्निना देहमानस्तु शूद्रमध्ये गतो रणे विस्मे दुर्गमे चैव भयाता शरणं गत। न तेषां जायते किंचित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखं भयं नहि। यस्तु भक्त्या सुमृता नूनं तेषां वृद्धि प्रजायते। ये त्वं स्मरन्ति देवीशे रक्षसे तना संशया। प्रेत समस्ता तु चामुंडा वाराही महिषासना ऐन्द्री गज समारूढ़ा वैष्णवी गरुड़ासना महेश्वरी वशारूढ़ा कुमारी शिखवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेत रूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरण भूषिता इत्येत्या मातरा सर्वा सर्वयोग समन्विता नाना शोभाढ्या नाना रत्नोपशोभिता दृश्यन्ते रथमारूढ़ा देव्या क्रोधा समाकुला शंख चक्र गदा शक्तिं हलं च मूसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शारङ्गमायुधम् उत्तमं दैत्यानां देहनाशाय भक्तानाम् अभयाय च धारयन्तायुधानीथं देवानां च हिताय वे। नमस्तेऽस्तु महारोद्री महाघोरपराक्रमे महाबली मुहूत्सहि महाभय विनाशिनी। त्राहि मां देवी दुष्प्रेखे शत्रूणां भयवर्धिनी प्राचां रक्षितु माम् ऐन्द्री अग्नेयाम् अग्नदैवता दक्षिणी अवतु वाराही नैऋत्कं खड्गधारिणी पितीचां वारुणी रक्षेद् वायव्या मगवाहिनी उदीचां पातु कौमारी ऐशान्या शूलधारिणी ऊर्ध्वं ब्राह्मणी मे रक्षेद् ददस्तदा वैष्णवी तथा एवं दश दशो रक्षे चामुंडा शववाहना जया मे चाग्रता पातु विजया पातु पृष्ठता। अचिता वामपार्श्वे तु दक्षिणे चापराजिता शिखाम् उद्योतिनी रखेत् उमा मूर्धिनि व्यवस्थिता मालाधरी ललाटे च ब्रवोरिखे यशस्विनी त्रिनेत्रा च ब्रवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षोर्मध्ये श्रोत्रयोर्दोरवासिनी कपोलो कालिका रखेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अद्रे चामृतकला जीवायां च सरस्वती दन्तानुरक्षित कुमारी कण्ठदेशे तु तञ्चण्डिका घण्टिका चन्द्रघण्टा च महामाया च तालुके कामाक्षी चुबकं रक्षेद् वाचा मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी सकन्दयो खड्गिनी रक्षेद् बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रखेत् अम्बिका चाङ्गुलेषु च नखाञ्छूलेश्वरी रखेत् कक्षो रखेत् कुलेश्वरी सतनो रखेत् महादेवी मनुशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रखेत् गुह्यां गुहेश्वरी तथा पूतना कामिका मेढ्रं गुदे महिषवाहिनी कठायां भगवती रखे जानुनी विंध्यवासिनी जङ्गे महाबला रखे सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे च तेजसी पादाङ्गुलीषु श्री रखे पादादस्थलवासिनी नखां तमिष्टां कराली च केशां चोदुर्वकेशिनी रोमकोपेषु कोबेरी त्वचां वागेश्वरी तथा रक्तमजा वसा मा संयासितमेधास्य पार्वती अन्त्राणि कालरात्रि च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखद ज्वालाम् अभेद्या सर्वसंदिशु शुक्रं ब्राह्मी मे रखे छायां छत्रेश्वरी तथा अहंकारा मनोबुद्धि रखे मे धर्मधारिणी प्राणापानो तथा व्यानम् उदानं च समानकं वरदहस्तं च मे रखे प्राणा कल्याण शोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वरजस्तमश्चैव रखे नारायणी सदा आयु रख्यत वाराही धर्मं रख्यत वैष्णवी यशकीर्तिं च लक्ष्मीं च धनं विद्या च चक्रणी गोत्रमिन्द्राणि मे रखेत् पशून् मे रखे चण्डिके पुत्रा रखे महालक्ष्मी भार्यां रख्यतु भैरवी पन्थानां सुप्ता रखे मार्गं खेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वथा स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष्मी देवी जयन्ते पापनाशिनी पदम् एकं न गच्छेतु यदि च चैषुभात्मना कवचेनाव्रतो नित्यं यत्र यत्रैव गच्छति तत्र तथार्थलाभश्च विजया सर्वकामिका यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् परमेश्वर्यम् अतुलं प्राप्स्यते भूतलेपमान् निर्भयो जाते मृत्या संग्रामेष्व पराजिता त्रैलोक्यत भवेत् पूजा कवचेनाव्रतोपमान् इदं ते देव्या कवचं देवानां दुर्लभं या पाठेत् प्रयतो नित्यं त्रिसन्ध्यायां श्रद्धयान्विता देवी कला भवेत् त्रैलोक्येष्व पराजिता जीवेत् वर्षशतं सागरम् अपमृत्यु विवर्जिते नश्यन्ते व्याध्या सर्वे लुप्ता विस्फोटकादया स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचरा खेचरा चैव जलजा चोपदेशिका सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिनीश्च महाबला ग्रहभूत पिशाचा च यक्षि गन्धर्व राक्षसा ब्रह्मराक्षसा वेताला कुष्माण्डा भैरवादया नश्यन्ते दर्शनात् कवचे हृदे समस्थिते मानो नितिर्भवेत् रागी तेजो वृद्धिकरं परं यस्सा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशती चण्डी कृत्वा कवचं पुरा यावत् भूमण्डलं दते सशैलावनकाननं तावत् तिष्ठति मेदिन्या सन्त्यपुत्रपौत्रिकी देहान्ते परमं स्थानं यस्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादिता लभते परमं रूपं शिवेन सह मोदिते। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चंडिका देव्यै शाप नाश अनुग्रहं कुरु कुरु स्वाहा। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चंडिका देव्यै शाप नाश अनुग्रहं कुरु कुरु स्वाहा। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चंडिका देव्यै शाप नाश अनुग्रहं कुरु कुरु स्वाहा। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चंडिका देव्यै शाप नाश अनुग्रहं कुरु कुरु स्वाहा। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चंडिका देव्यै शाप नाश अनुग्रहं कुरु कुरु स्वाहा। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चंडिका देव्यै शाप नाश अनुग्रहं कुरु कुरु स्वाहा। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चंडिका देव्यै शाप नाश अनुग्रहं कुरु कुरु स्वाहा। यह अमुक जन शापोद्धार यह जन कोर्मुत। अम पे उत्कीलन उत्कीलन मंत्र 21 लटि आसान परुन बह पर। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। ओम श्रीं क्लीं ह्रीं सप्तचटी चंडिके उत्कीलनम कुरु कुरु स्वाहा। यह महाराज अमुक उत्कीलन मंत्र। वह करो देवी हंद तम स्वरूपुक ध्यान यम सत सह इन राक्षसन यथ कोरोना वायरसस महाराक्षसन रक्त बीजस इत्यादि यमि रूप सह नाश करान वह करो तमि रूपुक ध्यान तो करो जप स्टार्ट। या माया मदकैटभ प्रमदिनी या मायिशन मौलिनी या दुम्री चंद्र मांट मदिनी या रक्त बीजाशिनी शक्ति शुंभ निशुंभ दैत्य दलनी या सदलकीमी परा सा देवी नवकुंठ मोति सहित मापात विशेवेश्वरी सा देवी नवकुंठ मोति सहित मापात माहेश्वरी। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वदा नमोस्तुते। ऐं क्लीं सौ। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वदा नमोस्तुते। ऐं क्लीं सौ। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वदा नमोस्तुते। ऐं क्लीं सौ। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वदा नमोस्तुते। ऐं क्लीं सौ। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वदा नमोस्तुते। ऐं क्लीं सौ। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वदा नमोस्तुते ऐं क्लीं सौ। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वदा नमोस्तुते ऐं क्लीं सौ। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वदा नमोस्तुते ऐं क्लीं सौ। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वदा नमोस्तुते ऐं क्लीं सौ। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वदा नमोस्तुते ऐं क्लीं सौ। शूलेन पाहिनु देवी पाहि खड्गेन चम्बके घण्टा सुनेन ना पाहि चापजान सुनेन च प्राचां रक्ष प्रतीचां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथवेश्वरी सोऽपि यानि रूपाणि त्रैलोक्ये विचरन्ति यानि चाथर्त्य घोराणि तैरक्ष्मा तथा भवं खड्गशूल गदादीनि यानि चास्त्राणि ते अम्बिके करपल्वसंज्ञेन तैरस्मा रक्ष सर्वथा सर्वस्वरूपे सर्वेशे सर्वशक्ते समन्वते भयभयस्त्राहिनु देवी दुर्गदेवे नमोस्तुते। रोगान् अशीषान् अपहं सुतुष्टान् रुष्टान्त कामान् सकलान् अभिष्टान् तमाशतानां न विप्नराणां तमाशतां हयाशयतां प्रयान्ति। यस्य प्रभावमतुलं भगवान् अनन्तो ब्रह्मा हरस्य न हि वक्तुम् अलं बलं च सा चण्डिका अखिल जगत परिपालनाय नाशाय चाय अशुभस्य मतिं करोतु। या श्री स्वयं सकतना भुवनेश लक्ष्मी पापात्मनां कृद्यां हृदेश बुद्धि श्रद्धां सतां कुलजन प्रभवस्य लज्जा तं तं नता सम्परिपाल देवी विष्णु शरणागतिनाथ परित्राण परायणा सर्वशास्त्र हरे देवी नारायणी नमोस्ते। सर्वमंगल मंगले शिवे सर्वार्थ साधके शरण्ये त्र्यंबके गौरी नारायणी नमोस्ते। परहूत प्रिया कांता कामनी पद्मलोचना प्रहलादिनी महामाता दुर्गा दुर्गत्यनाशिनी उगोर व्याधिनाशी च सर्वदुःख निवारिणी अष्टादशभुजा दुर्गाशी शारिका श्यामसुन्दरी निर्गुणी निष्कली नित्य सच्चित आनंद स्वरूपिणी नमस्तस्यै महादुर्गे पाहि मां शरणागता नमस्तस्यै महाकालिके शरणा पाहि मां शरणागता नमस्तस्यै महारागिणी पाहि मां शरणागता। श्री शारिकी शरणीतं मयिदासी दया करो। कंचुका स्तोत्रम् उत्तमं। शिवोवाच शनो देवी प्रवक्ष्यामि कुञ्जुका स्तोत्रम् उत्तमं। येन मन्त्रप्रभावेन चण्डी जपो शुभो भवेत्। न कवचं नार्गला स्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वर्चनं। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभं। गोपनीयं प्रयत्नेन संयो निरेव पार्वती मारणं मोहनं वश्यं स्तम्भो नो चाटिनादिकं। पाठन मात्रेण संसिद्ध्येत् कुञ्जिका स्तोत्रम् उत्तमम्। अथ मन्त्रम् ॐ ऐं ह्रीं क्लीं चामुण्डाय विचे ॐ गुलूं हुं क्लीं जुं सा ज्वलाय ज्वलाय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विचे ज्वल हं सं लं ख्यं फट् स्वाहा। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहरिणे नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्री च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धिं कुरुष मे। ऐंकारी सृष्टिरूपाय ह्रींकारी प्रतिपालक क्लींकारी कामरूपे बीजरूपे नमोस्तुते। चामुंडा चण्डघाती च येकारी वरदायिनी विचे चा भयदा नित्यं नमस्ते मंत्ररूपिणी। धाम धीं धूम दुर्जटि पत्नी वां वीं वूं वाग्देश्वरी क्रां क्रीं कूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुम हुम हुंकार रूपिण्ये झम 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 झम्बनादिन्ये भ्रां ब्रीं भ्रूं भैरवे भद्रे भवानी ते नमो नमः। अं कं चं टं तं पं यं शं वीं दुं ऐं बीं हं ख्यं धिजाग्रं धिजाग्रं त्रोटि त्रोटि दीप्तिं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां कीं कूं खेचरी तथा सां सीं सूं सप्तशती दिव्य मंत्रं सिद्धिं करोषु मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागत हेतवे अभक्तै नैव दातव्यं गोप्तं रखि पार्वती। यस्य कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धर्णे रोदनं यथा। देहे सौभाग्यम् आरोग्यं देहि मे परमं सुखं रूपं देहे जयं देहे यशो देहे दिशो जहि। ननन्दु साधका सर्वे विनश्यन्तु विदूषका अवस्थां शाम्भवीं नस्तु प्रसन्नस्तु गुरौ सदा। नमामि यामिनीनाथं लेखालं कुतपन्तनं भवामि बहुसन्तापनिर्वाणपं सदा नित्यम्। न जानामि ध्यानं तव चरणयो प्रतिजनं न जानामि न्यासं मनन मातर्गिरिजे तदै तत्क्षन्तव्यं न खलव शत्रुषा समुस्ते कपत्रो जायीते क्वचिदपि कमाता न भवति। मन्त्रहीनं क्राहीनं विधिहीनं यद्गतं तया तत्क्षमतां देवी कृपया परमेश्वरी। मन्त्रास्ता सफला सन्तु पूर्णा सन्तु मनोरथा श्रुत्राणां भुजनाशस्तु मित्राणां उदयस्तु। आयुरारोग्यम् ऐश्वर्यम् एतत् तृतीयम् अस्तु ते जीवो वयं तु शरद शतम्। अथ जूडित करवणे अपराध क्षमापन स्तोत्र। अपराध सहस्राणि क्रियन्ते अर्निशमया दासो अयमिति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि विसर्जनं पूजा चैवं न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत् पूजिता मया देवी परिपूर्णं तदस्तु मे। अपराधं शतं कृत्वा जगदम्बे चोचरेत् यां गतिं स्वामाप्नोति नातं ब्रह्मादयासुरा। सा अपराधो अस्मि शरणं प्रापसे त्वं जगदम्बिके। यदानाम् अनकम्प्योऽहं यस्य तथा कुरु। अज्ञानादिस्मृते भ्रान्त्या यनयूनम् अधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्माता सच्चिदानंद विग्रहे ग्रहणाचार्मि मां प्रीत्या प्रसीद परमेश्वरी। गुह्यात् गुह्यो गोप्ति त्वं ग्रहणा समृते कितं जपं सिद्धिर्भवतु मे देवी तत्प्रसादात् सुरेश्वरी। देहे सौभाग्यम् आरोग्यं देहि मे परमं सुखं रूपं देहे जयं देहे यशो देहे दिशो। सृष्टो संस्थापनाय त्रपहरणविदो मोहनेनो गृहेऽपि सर्वेषाम् अर्गलानां निजं महिमवशात् अक्रमेणैव यालं नित्यं क्रीडा प्रसक्ता रचित सकलं सात्मशक्त्या प्रपञ्चा सानात्राणाय भूयात् अप्मत वरदा भद्रकालीं च कालीं। सानात्राणाय भूयात् अप्मत फलदा भद्रकालीं च कालीं। भगवती करिन सोन मरो सफल।